ओम सहस्रारे महाचक्रे कर्पूरधवले गुरु पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसितांगो मां दिशि रक्षतु सर्वदा आग्नेयाचरुरु पातु दक्षिणे चण्डभैरवः अर्कत्रोधन पातु उन्मत्तः पातु पश्चिमे वायव्यं मां कपाली च नित्यं पायात् सुरेश्वरः। ॐ ह्रीं भैरवाय नमः। ॐ ह्रीं भूतनाथाय नमः। ॐ ह्रीं क्षेत्रज्ञाय नमः। ॐ श्री भैरवाय नमः। भीषणो भैरव पातु उत्तरास्यां तु सर्वदा।